नमस्कारः दर्शकाः। वार्तावल्याः एतस्मिन् विशिष्टे संवादक्रमे संस्कृतस्य कृते निजजीवनं समर्पिताय राष्ट्रपतिना सम्मानिताय प्रसिद्धाय संस्कृतलेखकाय चिन्तकाय संस्कृतकवये डॉक्टर बुद्धेश्वर षडङ्गीवर्याय सादरं नमः। नमो नमः। वार्तावल्याम् अभिनन्दनानि महोदय। स्वागतं सुस्वागतम्। महोदय, संस्कृतेन सम्बद्धेषु विभिन्नेषु क्षेत्रेषु अनेकवर्षेभ्यः भवान् सततं कार्यलग्नः अस्ति। अत्र एतत् ज्ञातुम् इच्छामि यत् कदा कथं च भवदीयं संस्कृतमयं जीवनं समारब्धम्। मम जन्मनः एव मम पिता उक्तवान् यत् अयमेव संस्कृतविद्वान् भविष्यति। एतदर्थम् अस्माकम् उत्कलस्य प्रसिद्धे आर्यसमाजस्य गुरुकुल आश्रमे मम प्रवेशः तेन कारितः। ततः प्रभृति नाम सप्तमकक्षातः प्रारभ्य गुरुकुलपरम्परायाम् एव अहं संस्कृतशिक्षां प्राप्तवान्। ततः आगत्य बालेश्वरमण्डले बागेश्वरी संस्कृतमहाविद्यालये, भोगराई मध्ये श्यामसुन्दर संस्कृतमहाविद्यालये, ततः जगन्नाथस्य कृपया पुर्यामेव संस्कृतसेवा निमित्तमेव अहं समयं प्राप्तवान्। तत्र प्रसिद्धाः विद्वांसः, प्रसिद्धाः भागवत प्रसाद त्रिपाठी महोदयाः, हरे कृष्ण सत्पथी महोदयाः प्रमुखाः आसन्। तेषां चरणकमले उषित्वा संस्कृतसाहित्यस्य, वैदिकसाहित्यस्य, उत्कलसाहित्यस्य च अध्ययनं मया अकारि। अस्तु महोदय, साम्प्रतं तु भवान् मणिपुरे तत्र संस्कृतस्य प्रचारप्रसारं करोति, संस्कृतम् अध्यापयति अपि। तर्हि भवान् तत्र सप्तभगिनीषु स्थापिते मणिपुरे यत्र हि प्राकृतिकवातावरणं, सौन्दर्यमयं वातावरणम् अस्ति, तत्र संस्कृतस्य कीदृशीं स्थितिं पश्यति भवान्? वस्तुतः सप्तभगिनी नाम्ना नामितः मणिपुर अत्यन्तं प्रकृतिदृष्ट्या सुन्दरं वर्तते। तत्र यः कोऽपि गच्छति संस्कृतस्य वातावरणम् अनुभवति। मया मणिपुरे अनुभूतः यत् अस्माकं भारतीय ज्ञानपरम्परा यावत् या प्राचीनपरम्परा वर्तते, वैदिकपरम्परा, इदानीं यावत् तत्रैव सम्यक्तया एव परिपालिता अस्ति। जनाः भारतीयवस्त्रं परिधानं कृत्वा विवाहादि कार्यक्रमे गच्छन्ति, श्राद्धादिकं कार्यक्रमे गच्छन्ति, ग्रामदेवत्याः पूजा भवति, प्रकृतिपूजनं भवति। अतः मया तु तत्र हृष्टचेतः एव कार्यं कर्तुं प्रारब्धम्। अहं तत्र संस्कृतस्य प्रचाराय स्वतन्त्रतया एव सङ्कल्पः गृहीतः। ते इदानीमपि हिन्दीं संस्कृतं च न प्रीणन्ति, तथापि मया प्रयासः कृतः। वैष्णवधर्मस्य प्रचाराय नेशनल् सेमिनार् जातीय आलोचनाचक्रं कृतं, ग्रामं ग्रामं गत्वा संस्कृते प्रचारं कृतं। तत्र तु दरिद्राणां कृते स्वतन्त्रतया एव स्थापितः अस्ति कैम्प्। तत्र गत्वा रिलीफ् कैम्प् मध्ये गत्वा औषधं खाद्यं च प्रदाय तेषां रुचिः संस्कृतं प्रति, एकस्य संस्कृतजनस्य यत् कर्तव्यं वर्तते तत् कर्तव्यं मया तत्र अकारि। एतदर्थं ते इदानीं प्रीताः सन्तः स्वयमेव आगच्छन्ति। अहो, मनोहरः एव परिवेशः भवति संस्कृतस्य। एतेन सम्बद्धः एव मम अग्रिमः प्रश्नः अस्ति महोदय, यत् तत्र छात्रेषु वस्तुतः सामान्यजनेषु संस्कृतस्य अध्ययनाध्यापनं भवान् कीदृक् गतिविधीनां प्रयोगं करोति, अथ ये संस्कृतज्ञाः सन्ति, संस्कृतं पठन्ति, तेषां जीवने संस्कृतं पठित्वा कथं परिवर्तनं पश्यति भवान्, विशेषतः छात्रेषु? अहं तु तत्र आदौ तु तेषां सामाजिकरीतिं पुनश्च रुचिं मया अनुभूतः, परीक्षितः। ते जनाः प्रकृतिप्रियाः, अतः तत्र गत्वा प्रथमतः एव ओपन् एयर क्लासरूम् मया एव निर्मितः। तेन किं न ओपन् एयर क्लासरूम् वृक्षस्य अधोभागे उषित्वा छात्राः पठन्ति। वृक्षस्य अधोभागे मया तु ब्लैक् बोर्ड् इव कृत्वा तत्रैव महाभाष्यस्य सूत्राणि, व्याकरणसूत्राणि, ज्योतिषस्य सूत्राणि, गीतावाक्यानि एव संस्थापितानि। तदनन्तरं ते तत्रैव उषित्वा वार्तालापं कुर्वन्ति, तदपि पश्यन्ति। ततः गत्वा संस्कृतस्य उच्चारणम् एव अहं तावत् कारितवान्। तेन किं, ते झटित्येव आगत्य आचार्याः किं वदन्ति, आचार्याः अस्माकं तु उपकारकाः, संस्कृतेन एव मया तु उक्तं यत् संस्कृतं यदि भवन्तः पठिष्यन्ति सम्पूर्ण भारतवर्षे कुत्रापि वृद्धिर्भविष्यति। सत्यं। केवलं मणिपुरी पठिष्यन्ति चेत् मणिपुरे एव भविष्यति। एतदर्थम् अस्माकम् आर्थिकसमस्यायाः दूरीकरणार्थं, सामाजिकचेतनायाः वर्धनार्थं संस्कृतं प्रति भवतां रुचिः अपेक्ष्यते। तदनन्तरमेव इदानीं संस्कृतस्य किमपि वातावरणं तत्र जातं, ते संस्कृतं पठितुम् आगच्छन्ति।
अस्तु महोदय, एतत् तु बहु सम्प्रेरणात्मकः विचारः यत् भवता तत्र छात्रान् उक्तवान्, भवता तत्र छात्राः उक्ताः यत् संस्कृतम् अधीत्य ते सम्पूर्णे अपि देशे कार्यं कर्तुं शक्नुवन्ति। अस्तु महोदय, बहु शोभनम्। अग्रे सरामः। भवान् प्रसिद्धः संस्कृतलेखकः, भवता अनेकानि पुस्तकानि लिखितानि, तत्र मर्त्यवैकुण्ठमहाकाव्यं पुस्तकमपि भवता रचितम्। मर्त्यवैकुण्ठमहाकाव्यस्य महत्त्वविषये कृपया दर्शकान् ज्ञापयतु, अथ वर्तमानसमये एतद् महाकाव्यं कथं लाभप्रदं भवितुमर्हति इत्यपि वदतु। मर्त्यवैकुण्ठमहाकाव्यस्य रचना मया तावत् साक्षात् भगवतः आशीर्वादेन एव कृता। पुस्तकस्य प्रमुखः विषयः भवति तिरुपतिस्थ भगवान् नारायणः वा सप्ताद्रिनाथ वेङ्कटाचलनाथ। अतएव वेङ्कटेशं मुररीकृत्य तत्र 43 सर्गाः सन्ति, प्रायशः सहस्राधिकाः श्लोकाः तत्र रचिताः। तत्र प्राचीनतत्त्वमुररीकृत्य अर्वाचीनकाले तस्य कः सम्बन्धः, अर्थात् नारीशिक्षायाः आवश्यकता, तत्रैव प्रसङ्गक्रमे सप्तम अष्टम नवमेषु नारीशिक्षाविषये, प्रकृतिसुरक्षायाः चिन्तनं, तदपि पर्यावरणचिन्तनं, भक्ति माध्यमेन राष्ट्रस्य रक्षा, राष्ट्रसमृद्धि कथं स्यात् तदर्थमेव तत्र मया तु बहवः श्लोकाः एव संस्थापिताः। अस्तु महोदय, अग्रे सरामः। तर्हि भवान् संस्कृतकविः अपि अस्ति। अत्र एकं निवेदनं यत् संस्कृतमाध्यमेन संस्कृतानां पद्यानां प्रयोगपुरस्सरं कथं संस्कृतं पाठयितुं शक्नुवन्ति जनाः, संस्कृतप्रेमिणः, संस्कृतशिक्षकाः वा, यदि भवान् अत्र संविभाजयति चेत् संस्कृतशिक्षकाः प्रेरिताः भविष्यन्ति? पश्यन्तु, संस्कृते भागद्वयमस्ति। केचित् तु शास्त्रम् अधीत्य शास्त्राणां भाषामेव प्रयोजयन्ति, केचित् तु नवीनाः शास्त्रस्य तत्त्वमुररीकृत्य सरलभाषाम् एव प्रयोजयन्ति। ये सरलभाषां प्रयोजयन्ति ते वस्तुतः एव धन्याः, ते तु प्रोत्साहनीयाः। किमर्थमिति कृते संस्कृते तत्त्वं वर्तते, पुनश्च भाषा तु सरला। ते किं कुर्वन्ति, आञ्चलिकभाषामुररीकृत्य भाषायां ये संस्कृतशब्दाः अस्ति, पश्यन्तु पश्चिमबङ्गे जनाः जलं वदन्ति, जलं खादामः, जलं पिबामः, झटित्येव जलं पिबामः यदि वदति संस्कृत बङ्गस्य कश्चन जनः झटित्येव वधूं पारयति। यदि आञ्चलिकभाषामुररीकृत्य ये शब्दाः तत्र सन्ति तेषां शब्दानां संस्कृतीकरणं स्यात् एवं संस्कृतीकरण माध्यमेन वयं पाठयामः, तर्हि इयं भाषा जनभाषा भवेत्, सर्वेषां प्राणेषु नवीनं स्पन्दमेव आनयति, नास्ति तत्र सन्देहस्य। अस्तु महोदय, भवान् संस्कृतकविः, संस्कृतकविना श्लोकपाठः, पद्यपाठश्रवणं वा तत्र चित्ताह्लादकं भवति। अत्र स्वीयां रचितां कवितां, प्रियां कवितां वा अत्र दर्शकान् श्रावयतु कृपया। मम कृते तु कवेः कृते सर्वाः कविताः प्रियाः, तथा मातुः कृते सर्वे सन्तानाः एव प्रियाः, तथापि पश्यन्तु, नवान्नभक्षणं जानन्ति, उत्कलस्य पश्चिमभागे नवसस्येष्टि क्रियते भाद्रवमासे। गणपति देवतायाः पूजनानन्तरं पञ्चमी तिथि आगच्छति, शुक्लपञ्चम्यामेव क्रियते। अस्तु, तादृशीं परम्परां मुररीकृत्य मया लिखितं। पश्यन्तु, संस्कृतप्रतिभा वर्तते, संस्कृतप्रतिभामपि सा कविता प्रकाशिता, इदानीं भवतां पुरस्तात् उपस्थापयामि। मतो भायान् माता कृषककुललक्ष्मीरविरता, श्रियं हन्ति श्रीर्जा सुरमुनिनिरेड्या कुणपजां, कृपादृष्ट्या भाद्रे जनयति हि धान्यं क्षितितले, क्युदार्तिं संहर्तुं हरवसति पदमा नररमा। भगवतः श्रीकृष्णस्य एव स्तुति। नमस्तुते कृष्णकुशाग्रबुद्धे, शास्त्राब्धिचारिन् जितमारगात्रिन्, तव प्रसादात् सरसं भवेन् मे, श्रीमर्त्यवैकुण्ठमिदं सुकाव्यम्। बहु शोभनं महोदय, बहु शोभनम्। अत्र भवता तत्र दर्शकान् अत्र भवता लिखिताः कविताः तत्र श्राविताः, भवते भूरिशः धन्यवादाः। संस्कृतं संस्कृतिः एव भारतम् अन्येभ्यः देशेभ्यः पृथक् करोति, एतस्मै कार्याय भवान् तत्र संलग्नः अस्ति।
संस्कृत तत्र भवता स्वीयविचाराः अपि अस्माकं दर्शकैः सह संविभाजिताः। मन्ये अस्माकं संस्कृतप्रियाः दर्शकाः, संस्कृतशिक्षकाः अपि भवतः विचारैः सम्प्रेरिताः भवेयुः। कार्यक्रमाय समयः प्रदत्तः।